श्रीमद्रामायणे सुन्दरकाण्डे त्रयस्त्रिंशः सर्गः। सोऽवतीर्य द्रुमात् तस्मात् विद्रुम् अप्रतिमाननः विनीतवेषकृपणः प्रणिपत्योपसृत्य च ताम् अब्रवीन्महातेजाः हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय सीतां मधुरया गिरा कानुपद्मफलासाक्षी क्लिष्टकौशेयवासिनी द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिते किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजं पुण्डरीकफलाशाभ्यां विप्रकीर्णमिवोदकं सुराणाम् असुराणां वा नागगन्धर्वरक्षसां यक्षाणां किन्नराणां वा का त्वं भवसि शोभने का त्वं भवसि रुद्राणां मरुतां वा वरानने वसूनां वा वरारोहे देवता प्रतिभासि मे किं नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषां श्रेष्ठा सर्वगुणान्विता का त्वं भवसि कल्याणी त्वम् अनिन्दितलोचने को बात्वा यदि वा मोहात् भर्तारम् असि ते क्षणे वसिष्ठं कोपयित्वा त्वं नासि कल्याण्यरुन्धती को नु पुत्रपिता भ्राता भर्ता वा ते सुमध्यमे अस्माल्लोकादमुं लोकं गतं त्वमनुशोचसि रोदनादतिनिश्वासात् भूमिसंस्पर्शनादपि न त्वां देवीम् अहं मन्ये राज्ञः संज्ञावधारणात् व्यञ्जनानि च ते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्यासि मे मता रावणेन जनस्थानात् बलात् अपहृतायते सीता त्वमसि भद्रं ते तन्ममा चक्ष्व पृच्छतः यथा हि तव वैदैन्यं रूपं चाप्यतिमानुषम् तपसा चान्वितो वेषः त्वं राममहिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तनहर्षिता उवाच वाक्यं वैदेही हनुमन्तं द्रुमाश्रितं पृथिव्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहं शत्रुसैन्यप्रमादिनः दुहिता जनकस्याहं वैदेहस्य महात्मनः सीता च नाम्नाहं भार्या रामस्य धीमतः समाद्वादश तत्राहं राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी ततस्त्रयोदशे वर्षे राज्ये सेक्ष्वागुनन्दनम् अभिषेचयितुं राजा सौभाध्याय प्रचक्रमे तस्मिन् सम्भ्रियमाणे तु राघवस्याभिषेचने कैकेयी नाम भर्तारम् इदं वचनमब्रवीत् न पिबेयं न खादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यद्दुक्तं त्वया वाक्यं प्रीत्या नृपतिसत्तम तच्चेन विततं कार्यं वनं गच्छतु राघवः स राजा सत्यवाग्देव्या वरदानम् अनुस्मरन् मुमोहवचनं श्रुत्वा कैकेय्या क्रूरमप्रियं तदस्तुस्तविरो राजा सत्ये धर्मे व्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत स पितुर्वचनं श्रीमान् अभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् तत्या न प्रतिगृह्णीयात् न ब्रूयात् किञ्चिदप्रियम् अपि जीवितमेह
जीवितहेतोर्वा अपि जीवितहेतोर्वा रामः सत्यपराक्रमः स विहायोत्तरीयानि महार्हानि महायशाः विसृज्य मनसा राज्यं जनन्यैमां समादिशत् साहं तस्याग्रतस्तूर्णं साहं तस्याग्रतस्तूर्णं प्रस्थिता वनचारिणे न हि मे तेन हीनाय वासस्वर्गेऽपि रोचते प्रागेव तु महाभागः सौमित्रिर्मित्रनन्दनः पूर्वजस्यानुयात्रार्थे द्रुमचीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुमान्य दृढव्रताः प्रविष्टा स्म पुरा दृष्टं वनं गम्भीरदर्शनं वसतो दण्डकारण्ये तस्याहम् अमितौजसः रक्षसापहृता भार्या रावणेन दुरात्मना भौमासौ तेन मे कालो जीविदानुग्रहः कृतः ऊर्ध्वं त्वाभ्यां तु मासाभ्यां ततस्त्यक्षामि जीवितम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 33 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।